नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः समास प्रकरणस्य आरम्भः कृतः। तत्र समास नाम किं, तस्य प्रभेदाः के, तत्र प्रक्रिया कथं भवति, तथा समासे पदद्वयं मिलित्वा अथवा अनेकपदानां समासः भवति, तत्र प्राधान्य कस्य पदस्य भवति तस्मिन् विषये किञ्चित् दृष्टं। पुनः एकवारं यत् पठितं तस्य आवर्तनं करोमि अधुना। एतदासीत् खलु अत्र समास नाम किं, तत्र कति प्रभेदाः, समासे कस्य प्राधान्यं, कस्य पदस्य प्राधान्यं भवति, तत् सः निर्णयः कथं कर्तुं शक्यते तस्मिन् विषये किञ्चित् अधीतम् आसीत्। अग्रे समासः नाम किं, किञ्चित् परिवर्तनं कृतं मया। तत्र समसनं समासः, समसनम् इत्यस्य अर्थः सरलः वर्तते, अनेकपदानाम् एकपदी भवनं समासः इति अर्थः, अथवा संक्षिप्तीकरणं संक्षेपकरणम् इति समासः, अनेकपदानां संक्षेपकरणम्। उदाहरणमस्ति सीतायाः पतिः, अत्र वस्तुतः पदद्वयं, सीतायाः इति एकं पदं, पतिः इति अपरं पदम्, उभेपि मिलित्वा किं भवति, सीतापतिः। समसनम् अभूत् अथवा संक्षेपकरणम् अभूत्, सीतापति इति अधुना एकपदमस्ति, अनेकपदानाम् एकपदी करणं समासः इति। अथवा अपरापि व्याख्या वर्तते, समस्यते, समस्यते नाम एकीक्रियते प्रयोक्तृभिः इति समासः। श्लोकः अपि तत्र वर्तते, विभक्तिर्लुप्यते यत्र तदर्थस्तु प्रतीयते पदानां चैकपद्यं च समासः सोऽभिधीयते। सः समासः इति अभिधीयते। कः समासः, यत्र अनेकपदानां, तदेव व्याख्या तु सा एव, अनेकपदानाम् एकपद्यं भवति, सः समासः। किन्तु यदा सः भवति, समासः भवति, तदा किं किं भवति, विभक्तिर्लुप्यते यत्र, यत्र विभक्तिः लुप्यते। पश्यन्तु, अत्र सीतायाः पतिः, सीतायाः इति षष्ठीविभक्त्यन्तप्रत्ययाः तत्र आसन्, तद्विभक्तिप्रत्ययानां लोपः अभूत्, केवलं किम् अवशिष्यते अधुना, प्रकृति यत् प्रातिपदिकम् आसीत् तदेव अवशिष्यते, सीता। तथैव पतिः इत्यत्र प्रथमा दर्शिता, किन्तु यदा समासः भवति तत्र सु इति प्रत्ययः भवति खलु प्रथमा विभक्तेः, तस्यापि लोपः भवति, तदनन्तरम् अवशिष्यते केवलं सीतापति इति, सीतापति। यदा तद्वत् रूपं भवति तदा तत्र पुनः तस्य प्रातिपदिक संज्ञा भवति, तस्य प्रकृतेः सीतापति इति रूपस्य प्रातिपदिक संज्ञा भवति, ततः पुनः स्वादिप्रत्ययाः आनीय तत्र योजयन्ति, ततः अनन्तरं पुनः सीतापतिः इत्यादिकं रूपं साधयितुं शक्यते। तदेव अत्र उक्तं, विभक्तिर्लुप्यते यत्र, किन्तु विभक्तेः यः अर्थः भवति तस्य लोपः न, सः तु प्रतीयते, सः तु तथैव भवति। यदा वयं वदामः सीतापतिः, तस्य अर्थः तु सीतायाः पति इति एव भवति। सो वेरी सिंपल थिंग एंड वेरी इंपॉर्टेंट श्लोक इज विभक्तिर्लुप्यते, the vibhakti pratyayas will disappear, but that meaning of that pratyayas, shashti, panchami, whatever, that is not going to disappear, that is going to be there even though there is no vibhakti pratyayas. And padanam, aneka padanam, there ekapadyam means sankshiптikaranam athva making them compound word, that is called samasa. समासः कुत्र प्रतीयते मीन्, अर्थः तु तत्र प्रतीयते, तत्रैव भवति इति अर्थः।
विभक्तिलोपः भवति, किन्तु विभक्तिलोपः कृते अपि अर्थः तु तत्र भवति एव। तत्तत् विभक्तिप्रत्ययानाम् अर्थः तु भवति एव इति अर्थः। तत्र केचन नियमाः अधुना द्रष्टव्याः। मुख्यनियमः अस्ति समासः तु सुबन्तानां भवति। नाम सुबन्तपदयोः मध्ये सुबन्तपदेषु च समासः भवति। पदद्वयम् आवश्यकं भवति अथवा बहूनि पदानि अपेक्षन्ते, किन्तु कीदृशानि पदानि? सुबन्तपदानि, न तु तिङन्त। क्रियापदेषु समासः न भवति इत्यर्थः, किन्तु क्वचित् सुबन्ततिङन्तयोः अपि समासः दृश्यते। तस्य रेयर एग्जाम्पल्स् खादत मोदता एहि यवम् इत्यादिकं। समासयुगपत् द्वयोः सुबन्तयोः अपि भवति, द्वन्द्वे तु युगपत् साइमल्टेनियसली बहूनां पदानाम् अपि भवति इति अर्थः। समास कुत्र भवति? पदद्वयं तु नित्यम् अपेक्षते, तत्र तु पदद्वयं तु भवति एव। अथवा तत्र बहूनि अपि पदानि भवन्ति चेत् तत्रापि समासः कर्तुं शक्यं, मुख्यत्वेन द्वन्द्वे। उदाहरणमपि तथा प्रदर्शितं। राज्ञः इति एकं पदं, पुरुषः इति द्वितीयं पदं, पदद्वयस्य तत्र समासः राजपुरुषः। कदाचित् बहूनां पदानाम् अपि भवति। उदाहरणमस्ति हरिश्च हरश्च गुरुश्च हरिहर गुरवः इति द्वन्द्वः। पुनः उच्यते तत्र सामर्थ्यं यदि अस्ति तदा एव समासः। परस्पर अन्वितयोः सुबन्तयोः समासः भवति। यदि अन्वयः वर्तते, सामर्थ्यं पदेषु वर्तते, आकांक्षा अस्ति। न्यायशास्त्रे अस्माभिः कदाचित् मया उक्तं स्यात्, तत्र वाक्यं नाम किं? यत्र सन्निधि, आकांक्षा तथा योग्यता भवति तदेव वाक्यं। समासे अपि तथैव। आकांक्षा नाम किं, योग्यता नाम किं, सन्निधि नाम किं, तस्य कृते उदाहरणानि यदि पश्यन्ति चेत् अवगन्तुं शक्यते। यथा आकांक्षा यदि पूर्णा न भवति चेत् तद् वाक्यं न भवितुम् अर्हति। उदाहरणं दीयते, अश्वः, गौः, अश्वः, तथा एकं पुनः प्रतिपाद्यते उदाहरणमत्र। गौः, अश्वः, पुरुषः पदानि सन्ति, किन्तु तत्र विशिष्टं क्रियापदं नास्ति इति कृत्वा तत्र तद् वाक्यं भवितुं नार्हति। कस्मात्? आकांक्षा अभावात्। तत्र आकांक्षा एव तथैव अवशिष्यते खलु, क्रियापदं नास्ति इति कृत्वा तद्वाक्यं न चेत् तद्वाक्यं भवितुं तत्र आकांक्षा अपि भवति, आवश्यकी भवति। तथैव योग्यता भवेत्। वह्निना सिञ्चति अथवा अग्निना सिञ्चति इति वाक्यं यदा वदामः, व्याकरणदृष्ट्या तु समीचीनमेव, विभक्तिदृष्ट्या समीचीनमेव, किन्तु तत्र योग्यता अस्ति वा तदपि द्रष्टव्यं भवति। वह्निना कः सेचनं कर्तुम् अर्हति? Nobody can sprinkle by fire. Sprinkling can happen by water only, right? Through water only he can or anyone can sprinkle. So योग्यता नास्ति इति कृत्वा तद् वाक्यं न। तथा सन्निधि अपि आवश्यकी भवति। सन्निधिः नाम किम्? एकं वाक्यम् अधुना उक्तं, हे राम, 1 घण्टा अनन्तरं वदामः गाम् आनय अथवा चायम् आनय चेत् तत्र तद्वाक्यं भवितुं नार्हति। कस्मात्? सन्निधि नास्ति पदानां। वाक्यं भवितुं तत्र सन्निधि अपि अपेक्षते, योग्यता अपि भवेत्। तथा किम् उक्तमासीत् मया? योग्यता, आकांक्षा अपि आवश्यकी, आकांक्षा इति त्रयम् आवश्यकं भवति। आकांक्षा, योग्यता तथा सन्निधि। तथैव समासे अपि तत्र किं भवेत्? एतत् सर्वम् आवश्यकं भवति। तदेव तस्य एव अत्र प्रतिपादनं वर्तते। सामर्थ्यं द्विविधं वर्तते। मुख्यत्वेन अस्माकं मुख्यविषयः वर्तते एकार्थीभावसामर्थ्यं समासे अपेक्षते। नाम किं?
पदद्वयं तु तत्र भवति एव, तत्र सन्निधिः अस्ति वा न वा, योग्यता अस्ति न वा, तत्सर्वं द्रष्टव्यं भवति। अत्र पश्यन्तु, भवति दर्शनं राज्ञः दर्शनं भवति, चोरस्य पुत्रः धावति। अत्र यद्यपि राज्ञः इति षष्ठ्यन्त वर्तते, पुत्रः इति अपि शब्दः वर्तते, किन्तु अत्र अन्वयः नास्ति पदानाम् इति कृत्वा तत्र राजपुत्रः इति समस्तपदं कर्तुं न पारयामः। अत्र तद् न भवितुम् अर्हति। कस्मात्? तत्र पदमध्ये सामर्थ्यं नास्ति अथवा तत्र अन्वयः नास्ति इति कृत्वा। तत्रैव अन्यदपि उदाहरणं मया अत्र स्थापितं। पश्यति कृष्णं श्रीतः देवदत्तस्य गुरुकुलं, तत्पुरुषसमासे श्रितातीत पतित इत्यादिकं सूत्रम् आगमिष्यति। तत्र कृष्णश्रितः अथवा कृष्णाश्रितः इति समासः भवति, किन्तु अत्र भवितुं नार्हति। कस्मात्? तत्र अन्वयः नास्ति। तथैव भार्याराज्ञः पुरुषः देवदत्तस्य, अत्रापि राज्ञः पुरुषः, अत्र समासः भवितुं नार्हति। अत्रापि न भवितुम् अर्हति। कृष्णं श्रितः कृष्णश्रितः इति भवितुं नार्हति। तथैव भार्याराज्ञः पुरुषः देवदत्तस्य, एतस्मिन् वाक्ये राज्ञः पुरुष, अत्र समस्तपदं भवितुं नार्हति। कस्मात्? तत्र योग्यता नास्ति, सन्निधिः नास्ति, अन्वयः नास्ति। राज्ञः पुरुषस्य अन्वयः भार्या इति पदेन सह अस्ति। राज्ञः भार्या, देवदत्तस्य पुरुषः, पुरुष इत्यस्य अन्वयः देवदत्तेन सह वर्तते इति कृत्वा तत्र समासः न। यत् समस्तपदं भवति तस्य समस्तपदस्य कृते सर्वदा एकं पूर्वपदं भवति, तथा एकम् उत्तरं पदं तु अपेक्षते एव। किन्तु तत्र पूर्वपदं मुख्यम् उत उत्तरपदं मुख्यम्, एतत् सर्वम् अस्माभिः ज्ञातम् एव। तत्र क्रियापदं किमपि स्थापयामश्चेत् कः मुख्यः इति लभ्यते एव। पीताम्बरः आगच्छति इति यदा वदामः तदा किं भवति? पीतम् आगच्छति वा, अम्बरम् आगच्छति वा, अथवा पीताम्बरधारी कश्चन अन्यः पुरुषः आगच्छति, तस्य ज्ञानं तु भवति एव। क्रियापदं यदि स्थापयामः तस्य ज्ञानं भवति। राजपुरुषः आगच्छति इति वदामश्चेत् राजसम्बन्धी यः पुरुषः अस्ति सः आगच्छति अथवा सः दूतः आगच्छति इति अर्थः। उत्तरपदार्थप्रधानः तत्र ज्ञायते। पीताम्बरः अथवा दशाननः आगच्छति इति वदामश्चेत् दशम आगच्छति उत आननम् आगच्छति, दशमपि नागच्छति आननमपि नागच्छति, अन्य पदार्थ प्रधानः बहुव्रीहिः रावणः आगच्छति, तत् क्रियापदेन ज्ञातुं शक्यते। अथवा एकम् उपायः क्रियापदं क्रिया अथवा गुणेन अपि अवगन्तुं शक्यते। किमपि तत्र विशेषणं योजयामश्चेत् ज्ञातुं शक्यते। क्रुद्धः दशाननः आगच्छति, क्रुद्धः कः इति वदामश्चेत् इति पृच्छामश्चेत् उत्तरमपि भवितुम् अर्हति रावणः, अन्य पदार्थ प्रधानः। अथवा सुन्दरः राजपुरुषः आगच्छति, तत्र राजा सुन्दरः वा पुरुषः सुन्दरः, तत् प्रश्नकृते ज्ञातुं शक्यते पुरुषः सुन्दरः, राजसम्बन्धी पुरुषः सुन्दरः इति उत्तरपदार्थ प्रधानः इत्यादिकम्। एतदपि ज्ञातमासीत्। भेदाः अव्ययीभावः प्रथमः, तत्पुरुषः द्वितीयः, तत्पुरुषे एव प्रकारद्वयं भविष्यति। तत्पुरुषस्य भेदः कर्मधारय, कर्मधारय इत्यस्य भेदः द्विगुः इति वर्तते। तथा बहुव्रीहि द्वन्द्वः। तत्र वस्तुतः समासः पंचधा इति वाक्यं वर्तते लघुसिद्धान्तकौमुद्यां। वस्तुतः चत्वारः प्रमुखाः भेदाः एते तत्पुरुषस्य प्रकारद्वयं पुनः, तथा एतेभ्यः भिन्नः एकः केवलसमासः, तस्य किमपि नाम विशिष्टं नास्ति इति वदन्ति। किन्तु तस्य कदाचित् सूत्रम् आगच्छति सः सुपा इति कृत्वा तस्य सुपा समासः इति अपि एकनाम वर्तते, अथवा केवलसमासः इति वदन्ति। तस्य विशिष्टं नाम केवल
नामयितुम् इति वदन्ति। अव्ययीभावस्य प्रकारः एतत् सर्वं पठिष्यामः एव, अधिकं मास्तु। एतद् अस्माभिः गतकक्षायां पठितम् आसीत्। कथम् अवगन्तव्यम्? अव्ययीभावः अस्ति वा, तत्पुरुषः अस्ति वा, द्वन्द्वः अस्ति वा, कथम् अवगन्तव्यम्? एतत् सर्वं मनसि भवेत्। प्रायेण पूर्वपदार्थप्रधानः अव्ययीभावः। अव्ययीभावं कथं ज्ञातव्यं? तत्र पदद्वयं भवति एव। सर्वत्र समासः यदा भवति पदद्वयं भवति, अथवा बहूनि अपि पदानि भवन्ति एव। तत्र पूर्वपदं सर्वदा अव्ययं भवति। किं भवति? पूर्वपदं तत्र अव्ययं भवति। अपरं यत् पदम्, उत्तरे यत् पदं भवति तद् अनव्ययं भवति, अव्ययं नास्ति। तद् मिलित्वा यत् समस्तपदं भवति खलु, तत् सर्वदा क्षम्यतां, तत् सर्वदा किं भवति? अव्ययं भवति। समास होकर के, यहाँ शक्ति है ऐसा नहीं चाहिए था, मैंने निकाल दिया, ठीक है। यदा समासः भवति तदा संपूर्ण समस्त पदस्य अव्यय इति संज्ञा भवति। तद् स्मर्तव्यम्। कथम् अवगन्तव्यम् इतोपि? यत्र समस्तपदे पूर्वपदं सर्वदा अव्ययं यदि पश्यामः चेत् सः अव्ययीभावः इति वदामः। यथाशक्ति तत्र स्थाने स्थाने तस्य विचारं कुर्मः। प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः। यस्मिन् समासे अथवा समस्तपदे यदि उत्तरपदं मुख्यं दृश्यते, प्रधानः, तस्य अर्थः यदि प्रधानवद् भासते चेत् तत्पदं किं? तत् सः समासः तत्पुरुषसमासः इति वदामः। उदाहरणमस्ति भूतबलिः अथवा राष्ट्रध्वजः अथवा राजपुरुषः इति प्रसिद्ध उदाहरणं तत्पुरुषस्य। तत्र मुख्यः कः? पुरुषः, राजसम्बन्धी पुरुषः इति। तत्पुरुषस्य एव भेदः वर्तते। तत्पुरुषः समानाधिकरणः कर्मधारयः तृतीयः, अथवा यत्र विशेषण विशेष्यं यत्र दृश्यते तत् कर्मधारय। उदाहरणं किं? महान् चासौ ईश्वरः इति महेश्वरः इति वक्तुं शक्नुमः, अथवा महान् च असौ देवः इति महादेवः। महान् इति तस्य विशेषणं वर्तते। महादेवः अथवा महेश्वरः अथवा राजर्षिः, राजा चासौ ऋषि इति राजर्षि, महर्षि। Sorry, I have to interrupt. Asau means what? I forgot. एषः, this is अस्मत् सर्वनाम, not अस्मद्, अधस् सर्वनाम। तस्य प्रथमविभक्ति एकवचनम्, अस्य अर्थः भवति दिस्। असौ गच्छति, असौ रामः गच्छति, ये राम जा रहे हैं अथवा ये राम जाता है। असौ। महान एषः देवः, ऐसा भी हम बोल सकते हैं, लेकिन असौ का प्रयोग सबसे ज्यादा होता है और वही यूज करते आ रहे हैं, ठीक। संख्या पूर्वो द्विगुः, तत्र संख्या पूर्वः भवेत्, पूर्वस्मिन् पदे संख्या भवेत् तदा तस्य द्विगुः इति नाम भवति। त्रयाणां भुवनानां समाहारः त्रिभुवनं, शताब्दिः, दशाब्दिः इत्यादिकं सर्वं भवति, सप्तलोकम् इति। अन्य पदार्थ प्रधानः बहुव्रीहि, यत्र अन्यस्य एव पदस्य प्रधानता भवति, अर्थस्य प्रधानता भवति। पीताम्बरः इति प्रसिद्धम् उदाहरणं। चेत् भवन्तः अत्र कदाचित् शङ्कामपि कुर्युः, यदि विशेषणविशेष्यसम्बन्धः यदि दृश्यते, एकस्मिन् पदे एव दृश्यते, चेत् सः कर्मधारय भवेत् खलु। अत्रापि विशेषणमस्ति एव, पीतमिति विशेषणम्। अम्बरमपि दृश्यते, कीदृशम् अम्बरं? पीतम् अम्बरं। कर्मधारय भवितुम् अर्हति वा न वा? भवितुम् अर्हति। यदि तत्र पीतमिति अम्बरस्य विशेषणमस्ति चेत्, उभयमपि यदि समान विभक्ति मध्ये अस्ति चेत्, किन्तु अत्र तु यदा कर्मधारय क्रियते तत्र किं भविष्यति? पीताम्बरम्
इति भविष्यति पदम्। पीताम्बरम् इति नपुंसकलिङ्ग भविष्यति। कस्मात्? अम्बर शब्दः नपुंसकलिङ्गे अस्ति इति कृत्वा। किन्तु अत्र पीतम् अस्य अस्ति, पीतम् अम्बरं यस्य अस्ति इति पुरुषविशेषः अस्ति, पुल्लिङ्गे अस्ति इति कृत्वा पीताम्बरः। यदि पुल्लिङ्गः शब्दः दृश्यते चेत् सः बहुव्रीहि समासः। अथवा पीताम्बरा, पीताम्बरी इति शब्दः वर्तते खलु, पीताम्बरी प्रसिद्धः महाराष्ट्रे तस्य पात्र, ताम्रपात्रं किं प्रक्षालयितुम् उपयोगः पीताम्बरी इत्यस्य। उभयपदार्थप्रधानः द्वन्द्वः, अयं तु बहु सरलः समासः, यत्र पदद्वयस्य अपि मुख्यता वर्तते। रामकृष्णौ आगच्छतः, रामः अपि आगच्छति, कृष्णः अपि आगच्छति, पदद्वयस्य तत्र उभयपदस्य तत्र प्रधानता वर्तते इति अर्थः। तदेव अत्र पुनः अधुना सिद्धान्तकौमुदी, लघुसिद्धान्तकौमुदी मध्ये यथा अस्ति पङ्क्तिशः वयं पठामः। समासः पञ्चधा। समासः तस्य प्रभेदाः कति? पञ्चप्रभेदाः। तत्र समास इति पदं नूतनम् अस्ति। समासः नाम किं? तत्र समसनं समासः, संक्षेपकरणं, संक्षिप्तीकरणम् अथवा अनेकपदानाम् एकपदीकरणं समासः इति अर्थः। तत्र पञ्चप्रकाराः वर्तन्ते, किन्तु तत्र आदौ केवलसमासः, प्रथमः समासः अस्ति केवलसमासः। सः केवलसमास इति उच्यते। नाम किं? तत्र विशेषसंज्ञा नास्ति, यथा अव्ययीभावः, तत्पुरुषः, द्वन्द्वः, द्विगुः, कर्मधारय इति विशेषसंज्ञा अस्ति। तादृशी विशेषसंज्ञा अस्मिन् समासे न भवति। अत्र केवलं मेर् समास इति संज्ञा भवति। सामान्यत्वेन यथा वदामः समासः इति वदामः, तदेव उच्यते। सः च विशेषसंज्ञा विनिर्मुक्तः केवलसमासः प्रथमः। उदाहरणं दीयते, पूर्वं भूतः, भूतपूर्वः छात्रः। तदेव अद्य पठिष्यामः कथं तद्रूपं भवति इति। एतदपि प्रायेण पूर्वपदार्थप्रधानः अव्ययीभावः इदं मुख्यं वाक्यम् अस्ति कुत्र? लघुसिद्धान्तकौमुद्याम्। इस कलर में यदि जो भी वाक्य आएगा ना वो लघुसिद्धान्तकौमुदी में रहेगा। प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः, अस्य विषये अपि दृष्टं। तत्पुरुषस्य भेदे कर्मधारये तदपि अधीतं। कर्मधारये भेदो द्विगुः तदपि ज्ञातमेव। सप्तर्षयः प्रायेण अन्यपदार्थप्रधानः बहुव्रीहिश्चतुर्थः। पीताम्बरः नाम विष्णुः रक्षति इति। प्रायेण उभयपदार्थप्रधानः इति। द्वन्द्वः रामकृष्णौ प्रायेण इति शब्दः प्रयुक्तः। नाम कदाचित् तत्र यूजुअली इट हैपन्स विथ पूर्व पदार्थ, उत्तर पदार्थ, etc., but sometimes it is not like that. Even though we say purva padartha pradhanah avyay bhava, sometimes we see some another example also, exceptions also we can see. So that's how prayena shabda is used. Now let's move to kevala samasa. केवल समासे शास्त्र विशेष संज्ञा नास्ति, तदेव पुनः रिपीटेशन वर्तते। विशेष संज्ञा नास्ति, विशेष नाम तस्य नास्ति, किन्तु तत् सूत्रम् एक तत्र आगच्छति, सः सुपा। तेन सूत्रेण किं भवति? अस्य किमपि नाम नास्ति इति कृत्वा किं वदन्ति? सुप्सुपा समासः इति केचन विद्वांसः तथा वदन्ति। एतं समासं सुप्सुपा समासः इति वदन्ति। अस्तु, उदाहरणं तस्य कृते प्रसिद्धम् अस्ति। एतत् पूर्वं भूतः, भूतपूर्वः, वागर्थौ इव, वागर्थाविव, न एकः नैकः इत्यादिकं सर्वं भवति। पठिष्यामः तत्। अधुना सूत्राणि तत्र लघुसिद्धान्तकौमुद्यां सन्ति। तत्र सूत्रं प्रदत्तं वर्तते, समर्तः पदविधिः इति पदं वर्तते। तस्य अर्थः कः सूत्रस्य? पदसंबंधी यो विधिः सः समर्थाश्रितो बोध्यः। मया पूर्वमेव उक्तं, यदा समासः करणीयः तदा पदमध्ये सामर्थ्यम् अस्ति वा न वा तद् ज्ञातव्यं भवति खलु।
तदेव एतत् सूत्रं वदति। समासकरणीयश्चेत् पदविधिकरणीयश्चेत् तत्र सामर्थ्यम् अपेक्षते। तदेव विषयः अत्र वर्तते। पदानि उद्दिश्य यत् कार्यं तदेव पदविधि इति शब्देन उच्यते। पदविधि नाम किं? पदानि उद्दिश्य यत् कार्यं क्रियते तत् पदविधिः इति वदामः। समासे पदयोः सामर्थ्यम् अपेक्षते। पदानां किम् अपेक्षते? सामर्थ्यम्। अत्र सामर्थ्य अभावात् अत्र राजपुरुष इति समासः, राजपुत्रः इति समासः भवितुं नार्हति। तद्विषये मया पूर्वमेव उक्तं। सामर्थ्यम् अस्ति चेत् तत्र समासः भवति। सामर्थ्यं नाम किं? परस्पर अन्वय योग्यता नाम किं? तत्र अन्वयः अस्ति वा न वा, आकांक्षा, योग्यता, सन्निधि अस्ति वा न वा, तत्सर्वं द्रष्टव्यं भवति। तदा एव समासः भवति। यदि तस्य अभावः वर्तते चेत् समासः न। एतद् उदाहरणम् अस्माभिः पूर्वमेव दृष्टम्। अस्तु, अग्रिमं सूत्रम् अस्ति प्राक्कडारात् समासः। अधुना तत्र कस्मिन् अधिकारे इदं सर्वं प्रचलति तस्य कृते एकं सामान्यसूत्रम् आगच्छति, प्राक् कडारात् समासः। अधुना किञ्चित् शास्त्रभागः तत्र भविष्यति। सो you have to go through this again and again. I have to listen again and again. So this will be little new prakriya for you, like how you used to form a ultimate form of sandhi. For similar process here will be, but there are some new sutras. So जब 2-3 कक्षा में उनको बार बार यूज करेंगे तो परिचित हो जाएंगे। शुरू में थोड़ा लगेगा कि ये क्या चल रहा है करके, लेकिन आगे जा करके सब क्लियर हो जाएगा। तो अधुना अस्य समास इति अधिकारः प्रचलति। तस्मिन् अधिकारे अधुना अन्यानि सूत्राणि आगमिष्यति। यानि सूत्राणि कदाचित् तत्पुरुष इत्यस्य भविष्यन्ति, कदाचित् अव्ययीभाव इत्यस्य भविष्यन्ति। तत्तत् अनुसारं तस्य नाम अपि भविष्यति। अधुना प्राक् कडारात् समासः इति एकं सूत्रम् अस्ति। तस्मात् सूत्रात् समास इत्यस्य अधिकारः प्रचलति, आरंभः भवति। यहाँ से लेकर के समास प्रकरण शुरू होगा, समास का अधिकार शुरू होगा। कुत्र पर्यन्तं सः प्रचलति? अष्टाध्यायी मध्ये कडारात् कर्मधारये, द्वितीय अध्यायस्य द्वितीयपादस्य 38 सूत्रपर्यन्तम् अस्य किं चलति? अधिकारः प्रचलति। आरभ्यते कुतः? द्वितीय अध्यायस्य प्रथमपादस्य तृतीयसूत्रम् आरभ्य, सूत्रात् आरभ्य इत्पर्यन्तं तस्य अधिकारः प्रचलति। तस्मिन् अधिकारे एव अव्ययीभाव, तत्पुरुषः इत्यादिकं सर्वम् आगच्छति। एतेषु सूत्रेषु यत् कार्यं विधीयते तत् समासः। अस्मिन् अधिकारे यत् यत् कार्यं तत्र क्रियते अथवा विधीयते, विधानं क्रियते, तत् समासः इति उच्यते। अस्मिन् अधिकारे एव अव्ययीभावादयः भिन्नाः भिन्नाः समासाः तत्र भवितुम् अर्हन्ति इति अर्थः। अधुना एतदस्ति अन्तिमं सूत्रं तत्र समासप्रकरणे। समासप्रकरणे नाम केवलसमासे सूत्रमस्ति सहसुपा, सुप्सुपासः वा समस्यते, समासत्वात् प्रातिपदिकत्वेन सुपो लुक्। अधुना एतत् सर्वं ज्ञातव्यम् अस्ति। प्रथमा पङ्क्ति अस्ति सुप् सुपासः समस्यते। एतत् सर्वम् अधुना एकं पङ्क्तिशः अहं भिन्नं स्लैड् निर्मितं मया। प्रथममस्ति सुप् सुपासः वा समस्यते। नाम किं? सुप् नाम सुबन्तपदं। तत् सुबन्तपदं, सुबन्तपदस्य सुपा तृतीय विभक्त्यन्तम् अस्ति। सुप् शब्दं यदि जगता, भूभृता इत्यादिकं यथा भवति तद्वत् सुपा इति तृतीयान्तरूपम्। एकं सुबन्तपदम् अन्येन सुबन्तपदेन सह विकल्पेन समस्यते। विकल्पेन भवन्तः सीतायाः पति इति अपि वाक्ये स्थापयितुं भवन्तः अर्हन्ति, अथवा सीतापतिः इति अपि वक्तुं पारयन्ति। विकल्पेन भवति इति कृत्वा तदेव उक्तम्। एकं सुबन्तपदम् अन्येन सुबन्तपदेन सह समस्यते।
अतः मया नियमः उक्तम् आसीत् समासः द्वयोः सुबन्तमध्ये भवति इति उक्तम् आसीत्, तिङन्तमध्ये न। तदेव अत्र कारणम्। यदा समासः भवति तदा षष्ठीविभक्त्यन्तं वा पञ्चमीविभक्त्यन्तं वा यद्भवति तद् विभक्तिप्रत्ययानां लोपः भवति। कस्मात् उच्यते समासत्वात् प्रातिपदिकत्वेन सुपो लुक्, सुपः लुक् नाम किं, सुबन्तप्रत्ययानां लुक् भवति। प्रक्रियायां तत्र दर्शयामः षष्ठीविभक्ति अस्ति, प्रथमा विभक्ति अस्ति, किन्तु यदा समासः भवति तदा विभक्तिप्रत्ययानां लोपः भवति। तत्र एकं सूत्रमपि आगमिष्यति, तेन भविष्यति। ठीक है। उदाहरणं किं, सीतायाः पति, तस्य अलौकिकविग्रहं यदा कुर्मः तदा सीता ङस् इति षष्ट्यन्तप्रत्ययरूपं, पति प्लस सु इति प्रथमान्तः, सु औजस् इत्यस्य प्रथमान्तः अयं प्रत्ययः, तस्य लोपः भविष्यति। अवशिष्यते किं, सीता पति। तत् एकत्रीभूत्वा तत्र पुनः स्वादिप्रत्ययः ऐड् क्रियन्ते, सु औजस् तत्र प्रत्ययः ऐड् क्रियन्ते, तेन किं, सीतापतिः इति रूपं भवति। तद् पद पङ्क्तिद्वयं मया व्याख्यातं। सुपासः वा समस्यते नाम किम्, एकं सुबन्तपदम् अन्येन सुबन्तपदेन सह समस्यते, समासः भवति। समासत्वात् यदा समासः भवति तदा प्रातिपदिकत्वेन सुपः लुक् भवति, प्रातिपदिकस्य सुपः लुक् भवति, विभक्तिप्रत्ययानां लोपः भवति। अग्रिमं वाक्यमस्ति परार्थाभिधानं वृत्तिः। अधुना परार्थाभिधानं वृत्तिः नाम किं, तस्मिन् विषये किञ्चित् वदामः। पर नाम अन्यम्, अर्थ नाम भवन्तः जानन्ति एव, अर्थ नाम मीनिंग। सो परः अर्थः यया अभिधीयते सा वृत्ति, जिसके द्वारा कुछ अर्थ बताया जाता है उसको क्या बोलते हैं, वाक्य वृत्ति बोलते हैं। उदाहरणं पश्यामः। राज्ञः पुरुषः इति शब्दद्वयम् अस्ति, पदद्वयम्। राजपुरुषः यदा समस्तपदं भवति तस्य समस्तपदस्य अर्थं यदि किमपि प्रतिपादयति, यद् वाक्यम् अर्थं प्रतिपादयति तद्वाक्यं किं, वृत्तिः। राज्ञः पुरुषः, अत्र राजा तथा पुरुषः एतत् शब्दाभ्यां भिन्नः अर्थः यदि लभते, सः भिन्नः अर्थः केन लभते अथवा कया लभते, वृत्त्या लभते। पश्यन्तु, राजपुरुषः इति उदाहरणं, राज्ञः पुरुषः, तत्र पर अर्थस्य अभिधानं करोति, सा वृत्ति इति कथ्यते। नाम किम्, अत्र पर अर्थः कः, यदा राजपुरुषः वदामः तदा परः अर्थः भवति, अन्यः अर्थः भवति राजसम्बन्धी पुरुषः, सः अन्यः अर्थः, सः परः अर्थः, येन वाक्येन लभते सा वृत्ति इति शब्देन कथ्यते इति अर्थः। सा वृत्ति पञ्चधा भवति। पुनः अस्मिन् तु समास इति पदम् आवश्यकं भविष्यति। वृत्तयः पञ्चवृत्तयः सन्ति। कृत्, तद्धित, समास, एकशेष, सनादि, सनाद्यन्त धातुरूपा। कृत् तत्र स्थापितमेव, कृदन्तवृत्ति प्रथमा वृत्ति भवति। तत्र किं किं भवति, प्रकृतिपदं वर्तते तथा तेन सह कृत् प्रत्ययः योजितः अस्ति चेत् स कृदन्तवृत्ति इति कथ्यते। उदाहरणमस्ति कुम्भकारः, कारकः, हारकः, तदस्ति कृदन्तवृत्ति। तद्धितवृत्ति नाम तत्र किं भविष्यति, तत्र किमपि पदं भविष्यति, तेन सह तद्धितप्रत्ययः योजितः भवति। उदाहरणं दशरथ इति अस्ति, तेन सह यदि तद्धितप्रत्ययः ऐड् क्रियते चेत् दाशरथी, वसुदेव इत्यस्य वासुदेवः इत्यादिकं तद्धितवृत्ति इति उच्यते। अधुना समासवृत्ति सरलं वर्तते, तत् स्मर्तव्यं भवति। यत्र पदद्वयम् अथवा अधिकानि पदानि मिलित्वा यः अर्थः लभते तत् समासवृत्ति। उदाहरणं किं, राज्ञः पुरुषः, राजपुरुषः, राजसम्बन्धिपुरुषः इति। एकशेषवृत्ति नाम किम्, एतदपि मुख्यम् आगमिष्यति अन्ते। पदद्वये अथवा अधिकेषु पदेषु यदा एकमेव पदम् अवशिष्यते स एकशेषवृत्ति कथ्यते। उदाहरणं किं, माता च पिता च पितरौ इति एकशेषवृत्ति। सनाद्यन्तवृत्ति नाम किं, यत्र प्रकृति नाम एकं पदं भवति तस्य अन्ते सनादिप्रत्ययाः ऐड् क्रियन्ते। उदाहरणं किं,
पुत्रः आत्मानम् इच्छति इति पुत्रीयति, गरुडायते, मृगायते, एतादृशानि क्रियापदानि भवन्ति खलु, तत्र सन्नन्तवृत्तिः भवति। तथा पि पठिष्यति नाम किं, पठितुम् इच्छति, तत्र सनादिप्रत्ययाः तत्र योजिताः। अत्र मुख्यत्वेन किं स्मर्तव्यं, समासवृत्ति एकशेषवृत्ति। समासवृत्ति नाम किं, पदद्वयं मिलित्वा अथवा अधिकानि पदानि मिलित्वा यदि कश्चन परः अर्थः, नूतनः अर्थः, भिन्नः अर्थः यदि लभते चेत् सा समासवृत्ति इति कथ्यते। अवगतं? सरलम्। परार्थाभिधानं वृत्ति, परस्य अर्थस्य अभिधानं यदि करोति सा वृत्ति इति शब्देन कथ्यते। वृत्त्यर्थावबोधकं यद् भवति वाक्यं, तद्वाक्यं विग्रहः इति उच्यते। विग्रह नाम किं, वृत्तेः यः अर्थः तद् अर्थं बोधयितुं यदि वाक्यं तत्र भवति तदेव वाक्यं विग्रह इति नाम्ना ज्ञायते। उदाहरणं किं, कृदन्तवृत्ति तद्धितवृत्ति अस्ति, दाशरथी इति पदमस्ति। तस्य पदस्य अर्थः यदि किमपि वाक्यं प्रतिपादयति, दशरथस्य अपत्यम्, एतत् किं भविष्यति अधुना, तस्य विग्रहः। दाशरथी इति पदस्य विग्रहः किं, दशरथस्य अपत्यं। तथैव अन्यदपि ज्ञातव्यं, पुत्रीयति, पुत्रम् आत्मनः इच्छति इति पुत्रीयति, एतद् किमस्ति अधुना, इदमस्ति विग्रहवाक्यम्। एतत् सनाद्यन्त वृत्ति अस्ति, इदं तद्धितवृत्ति अस्ति, इदं समासवृत्ति अस्ति, इदं किमस्ति, इदं वाक्यमस्ति, विग्रहवाक्यम् अथवा विग्रहः इति उच्यते। सरलमस्ति। अधुना पुनः लघुसिद्धान्तकौमुद्याम् आगच्छामः। परार्थाभिधानं वृत्तिः, वृत्त्यर्थावबोधकं वाक्यं विग्रहः। अधुना विग्रहः द्वेधा भवति अथवा द्विधा भवति, लौकिकः अलौकिकश्च इति द्विधा। सः विग्रहः लौकिकः अपि भवति अलौकिकः अपि भवति। कथं, पूर्वं भूतः इति लौकिकविग्रहः, यदा तस्य समस्तपदस्य विग्रहं कुर्मः सः विग्रहः द्विधा भवति। एकः भवति लौकिकः नाम किं, तत्र यत् विभक्तिपदं लुप्तम् आसीत् तत् पुनः आनीय स्थापयामः। राजपुरुषः, यदा विग्रहं कुर्मश्चेत् किम् आगमिष्यति, तत्र विभक्ति आगमिष्यति, राज्ञः पुरुषः। पीताम्बरः इति समस्तपदं विग्रहं कुर्मश्चेत् पीतम् अम्बरं यस्य अस्ति इति पीताम्बरः। तत्र विभक्ति लोपः यः अस्ति सः पुनः आनीय स्थाप्यते, उपस्थाप्यते, सः लौकिकविग्रहः। अलौकिकविग्रहः कः, यत्र विभक्तिप्रत्यय दर्शनं तत्र कारयते, क्रियते। यथा पूर्व अम् इति द्वितीयान्त प्रत्यय अस्ति, अम्, भूत प्लस सु, सु इति प्रथमान्त प्रत्यय। अयम् अलौकिकविग्रहः। अयम् अलौकिकविग्रह प्रक्रिया दशायां भवति, उपयुज्यते। हाँ, तो कौन सी विभक्ति में था पूर्वम पदम, द्वितीया में था ना, तो द्वितीया दिखाने के लिए वो अम प्रत्यय यूज करेंगे। भूतः ये कौन सी विभक्ति में, प्रथमा में, तो